इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् आवर्तनो निवृत्तात्मा अमृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः आवर्तनः आवर्तयति इति आवर्तनः ऋतुवर्तने इति धातुः आङ् उपसर्गः ऋतुवर्तने इति धातुः ततः कर्तरि ल्युट् प्रत्ययः आवर्तयति यः संसारचक्रम् आवर्तयति प्राणिनां कर्मफलानुसारेण यः भगवान् इदं संसारचक्रं पुनः पुनरावर्तयति सः आवर्तनः इति स्तूयते। आवर्तनाय नमः। निवृत्तात्मा निवृत्तः निवृत्तश्चासौ आत्मा च निवृत्तात्मा निवृत्तस्वरूपः इत्यर्थः। यद्यपि इदं सर्वं करोति तथापि भगवतः कर्मसम्बन्धाभावात् कुत्रापि लेपो नास्ति इति कृत्वा सर्वेभ्यो विषयेभ्यः अयं निवृत्तः वर्तते भगवान् इति कृत्वा निवृत्तश्चासौ आत्मा निवृत्तात्मा अथवा निवृत्तः आत्मा यस्य सः निवृत्तात्मा आत्मशब्दः स्वरूपपरः इति स्वीक्रियते चेत् इत्थं व्याख्यातुं शक्यते। निवृत्तो नाम सर्वेभ्यः विच्छिन्नः असंसक्तः इत्यर्थः। वृतधातोः कृतप्रत्ययः नि इति उपसर्गः वृतधातुः कृतप्रत्ययः निवृत्तः इति रूपं भवति। निवृत्तात्मने नमः इति प्रयोक्तव्यं। ततः संवृतः इति अत्रापि वृतधातुर्न भवति वृण्यधातुः। वृतधातुश्चेत् वृत्तः इति भविष्यति। तदेव पूर्वस्मिन् पदे दृष्टम्। अत्र तु वृण्यधातुः वृण्यवरणे इति आवरणार्थकः वृण्यधातुः। तस्मात् धातोः कृतप्रत्ययः तम् इति उपसर्गः तर्हि संवृतः इति लभ्यते। अविद्यया आवृतः इत्यर्थः। वास्तविकं स्वरूपम् अविद्यया आवृतम् अस्मान् प्रति, यद्यपि स्वं प्रति न आवृतं तथापि अस्मान् प्रति आवृतम् इति कृत्वा अविद्यावृतः इत्यर्थः विवक्षितः। संवृतः इति पदं प्रयुक्तं। संवृताय नमः इति प्रयोक्तव्यम्। अनन्तरं संप्रमर्दनः संप्र इति उपसर्गद्वयं मर्दनः इति ल्युडन्तशब्दः मृदक्षोभे इति कश्चन धातुः। मृदक्षोभे इति धातोः ल्युट् प्रत्यये मर्दनः इति भवति। सम्यक् मर्दयति इति संप्रमर्दनः सम्यक् प्रमर्दयति प्रकर्षेण मर्दयति। कान् मर्दयति इत्युक्ते लोकविरुद्धान् जनान् दण्डयति भगवान् इत्यभिप्रायेण संप्रमर्दनः इति रूपं। संप्रमर्दनाय नमः इति। अनन्तरम् अहः संवर्तकः अहः संवर्तकः इति मिलित्वा अहः संवर्तकः इति नाम भवति। हा धातोः कनिन् प्रत्ययः हा धातोः कनिन् प्रत्यये पूर्वं नञ् च यदा भवति तदानीम् अहः इति लभ्यते। अहः संवर्तकः इत्यत्र पूर्वदेव वृतुधातोः ण्यन्तं कृत्वा अनन्तरं नुल् प्रत्ययः कर्तव्यः तदानीं संवर्तकः इति लभ्यते। अन्यां संवर्तकः सम्यक् प्रवर्तकः सम्यक् वर्तयति इति संवर्तकः। अहः संवर्तकाय नमः। अन्यां संवर्तकाय प्रवर्तकाय दिनानां प्रवर्तकाय नमः इति अभिप्रायो लभ्यते। अनन्तरं वह्निः वह्निशब्दः पूर्वमागतः अग्निरूपेण देवानां हव्यं वहति इति कृत्वा यथा वह्निः हव्यवाहकः भवति तद्वत् भगवान् अपि वह्निः इति स्तूयते। वह्निः इति शब्दस्य निष्पत्तिस्तु कथमिति चेत् वः प्रापणे इति धातुः तस्मात् निप्रत्ययः वह्निः इति लभ्यते। इकारान्त पुल्लिङ्गशब्दः वह्नये नमः इति चतुर्थ्यां भवति। अनन्तरम् अनिलः तत्त्वादिगुणानाम् अनादाता अस्वीकर्ता तत्र ला आदाने इति धातुः। यः स्वीकरोति सः लाति। अत्र विषयाणाम् अनादाता यः विषयान् न स्वीकरोति भोग्यत्वेन न स्वीकरोति इति व्युत्पत्तिः प्रदर्शयितुं शक्यते। नञ् समासः अयं भवति। प्रथमतः ला आदाने इति धातोः नि इति उपसर्गं च कृत्वा अग्रे कप्रत्ययं च कृत्वा निलः इति रूपं सम्पादनीयम्। अनन्तरं न निलः अनिलः इति कर्तुं शक्यते। अथवा
लीङ् श्लेष्मणे श्लेषणे इति कश्चन धातुः लीङ् श्लेषणे इति धातोः नि उपसर्गं कृत्वा अच् प्रत्यये कृते नीलः इति लभ्यते नाशः इत्यर्थो भवति न विद्यते नीलः यस्य सः अनिलः इति बहुव्रीहिः कर्तुं शक्यते अनिलाय नमः इति च चतुर्थ्यां प्रयोगो भवति अनन्तरं धरणीधरः धरणीं धरति इति धरणीधरः धरण्याः धरः इति वा धरणीधरः पुराणानुसारेण भगवान् शेषरूपं प्राप्य अथवा वराहरूपं धृत्वा वा धरण्याः धारणं कृतवान् इति कथायां भवति तदनुसारेण भगवान् धरणीधरः भवति धरणी इत्यत्र धृञ् धातुः धृञ् अवस्थाने इति धातुः ध्रियते ध्रियते इति धरणी ध्रियते इत्युक्ते स्थिरं स्थिररूपेण अवतिष्ठते इत्यर्थे ध्रियते इति धरणी धृञ् अवस्थाने इति धातुः तस्मात् धातोः कर्तरि इनि प्रत्ययः धरणी इति भवति स्त्री प्रत्यये च कृते नीष् प्रत्यये कृते धरणी इति भवति अनन्तरं धृञ् धातोः एव अच् प्रत्यये कृते धरः इति भवति धरण्याः धरः धरणीधरः इति पदं समस्तं पदं लभ्यते धरणीधराय नमः इति च प्रयोगो भवति।